षट्पञ्चाशत् सर्गः वत्सरावधिकरणम् साततोक्ता तु वैदेही निर्भया शोककर्षिता तृणमन्तरतः कृत्वा रावणं प्रत्यभाषत राजा दशरथो नाम धर्मसेतुरिवाचलः सत्यसन्धपरिज्ञातः यस्य पुत्रः स राघवः रामो नाम स धर्मात्मा त्रिषु लोकेषु विश्रुतः दीर्घबाहुर्विशालाक्षः दैवतं सपतिर्मम इक्ष्वाकूणां कुले जातः सिंहस्कन्धो महाद्युतिः लक्ष्मणेन सह भ्रात्रा यस्ते प्राणान् हरिष्यति प्रत्यक्षं यद्यहं तस्य त्वयास्यां धर्षिता बलात् शयिता त्वं हतः सङ्ख्ये जनस्थाने यथा खरः ययेते राक्षसा प्रोक्ताः घोररूपा महाबलाः राघवे निर्विशा सर्वे सुपर्णे पन्नगा यथा तस्य जाविप्रमुक्तास्ते शरा काञ्चन भूषणाः शरीरं विदमिष्यन्ति गङ्गाकूलमिवोर्मयः असुरैर्वासुरैर्वा त्वं यद्यवध्योऽसि रावण उत्पाद्य सुमहद्वैरं जीवंस्तस्य न मोक्ष्यसे सते जीवितशेषस्य राघवोऽन्तकरो बली पशोर्युपगतस्येव जीवितं तव दुर्लभम् यदि पश्येत् स रामस्त्वां रोषदीप्तेन चक्षुषा रक्षस्त्वमध्य निर्दग्धः यथा रुद्रेण मन्मथक यश्चन्द्रं नभसो भूमौ पातयेन्नाशयेत् वा सागरं शोषयेद्वापि ससीतां मोचयेदिक गतायुस्त्वं गतश्रीकः गतसत्त्वो गतेन्द्रियः लङ्का वैधव्यसंयुक्ता त्वत्कृतेन भविष्यति न ते पापमिदं कर्म सुखोदर्कं भविष्यति याहं नीता विना भावं पतिपार्श्वात्त्वया बलात् स हि देवरसंयुक्तः मम भर्ता महाद्युतिः निर्भयो वीर्यमाश्रित्य शून्ये वसति दण्डके स ते दर्पं बलं वीर्यम् उत्सेकं च तथाविधम् अपनेष्यति गात्रेभ्यः शरवर्षेण संयुगे यदा विनाशो भूतानां दृश्यते कालचोदितः तदा कार्ये प्रमाद्यन्ति नरा कालवशं गताः मां प्रदृश्य सते कालः प्राप्तोऽयं राक्षसाधम आत्मनो राक्षसानां च वधायान्तःपुरस्य च न शक्या यज्ञमध्यस्था वेदि सृभाण्डमण्डिता द्विजातिमन्त्रसम्भूता चण्डालेनावमर्दितुं तथाहं धर्मनित्यस्य धर्मपत्नी पतिव्रता त्वया स्प्रष्टुं न शक्यास्मि राक्षसाधमपापिना क्रीडन्ती राजहंसेन पद्मषण्डेषु नित्यदा हंसी सा तृणषण्डस्तं कथं द्रक्ष्येत मद्गुकम् इदं शरीरं निःसंज्ञं बन्धवाखादयस्व वा नेदं शरीरं रक्ष्यं मे जीवितं वापि राक्षस न तु शक्ष्याम्युपक्रोशं पृथिव्यां दातुमात्मनः एवमुक्त्वा तु वैदेही क्रोधात् सुपरुषं वचः रावणं मैथिली तत्र पुनर्नोवाच किञ्चन सीताया वचनं श्रुत्वा परुषं रोमहर्षणं प्रत्युवाच ततः सीतां
भय संदर्शनम वचग शृणु मैथिली मद्वाक्यम मासान द्वादश भामिनी काले नानेन नाभ्येषि यदि मां चारुहासिनी ततस्त्वां प्रातराशार्थं सुदाश्चेत्स्यन्ति लेशशः इत्युक्त्वा परुषं वाक्यं रावणः शत्रुरावणः राक्षसीश्च ततः क्रुद्धः इदं वचनमब्रवीत् शीघ्रमेव हि राक्षस्यः विकृता घोरदर्शनाः दर्पमस्याविनेश्यध्वं मांसशोणितभोजनाः वचना देवतास्तस्य सुघोरा राक्षसी गणाः कृतप्राञ्जलयो भूत्वा मैथिलीं पर्यवारयन् सदा प्रोवाच राजासौ रावणो घोरदर्शनः प्रचाल्य चरणोत्कर्षैः दारयन्निव मेदिनीम् अशोकवनिका मध्ये मैथिली नीयतामियं तत्रेयं रक्ष्यतां गूढं युष्माभिपरिवारिता तत्रैनां तर्जनैर्घोरैः पुनः सान्त्वैश्च मैथिलीम् आनयध्वं वशं सर्वाः वन्यां गजवधूमिव इति प्रतिसमादिष्टाः राक्षस्यो रावणेन ताः अशोकवनिकां जग्मुः मैथिलीं प्रतिगृह्यतु सर्वकालफलैर्वृक्षैः नानापुष्पफलैर्वृतां सर्वकालमदैश्चापि द्विजै समुपसेवितां सा तु शोकपरीताङ्गी मैथिली जनकात्मजा राक्षसी वशमापन्ना व्याघ्रीणां हरिणी यथा शोकेन महता ग्रस्ता मैथिली जनकात्मजा न शर्म लभते भीरुः पाशबद्धा मृगी यथा न विन्दते तत्र तु शर्म मैथिली विरूपनेत्राभिरतीव तर्जिता पतिं स्मरन्ति दैतं च दैवतं विचेतना भूद्भयशोकपीडिता इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां अरण्यकाण्डे वत्सरावधिकरणं नाम षट्पञ्चाशत् सर्गः।